भारतस्य संविधानम् उद्देशित वयं भारतस्य जना भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं संविधाननिरपेक्षं लोकतन्त्रात्मकं गणराज्यं दातुं तस्य संस्कारनागरिकान् च सामाजिकम् आर्थिकं राजनैतिकं च न्यायं विचारस्य अभिव्यक्तेः आस्थायाः धर्मस्य उपासनायाश्च स्वतन्त्रता प्रतिष्ठायाः अवसरस्य च सर्वतां प्राप्तुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकतायाः क्षमतायाश्च सुनिश्चयितां बन्धुतां वर्धयितुं कृतदृढसङ्कल्पा अस्याम् अस्मदीयायां संविधानसभायां अध्यक्षस्य नवचत्वारिंशत्तमं वर्षे नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के षडधिकं द्विसहस्रतमवर्षं संवत्सरे वायुशेषे शुक्लपक्षे शुक्लयां तथा रूपेण इदं संविधानम् अङ्गीकृतम् अधिकृतम् आध्यात्मिकं च कुर्मः. धन्यवादाः.